अन्ते गणपत्या समीपे पूजा, नाना देवादेवी पूजा, ब्राह्मण समीपे संकल्प अहं कुर्मः। ध्वजाग्रते द्रमुचे ज्योति ज्योतिर्गत सुमन संकल्पमस्तु। आ संकल्प शुभं भवतु, शुभं भवतु, शुभं भवतु। पाति उल्टे जकले पाति द्वारा नमः ब्राह्मण्य देवाय गो ब्राह्मण हिताय च जगदीशाय कृष्णाय गोविंदाय नमः नमः। शुक्ल यजुर्वेद काण्व संहिता उपसंहिता घृत कुश सीमान प्रशांत देवसन अस्माकं ब्राह्मणाय वर्ण पूज्यार्थं गुपाकदानं समर्पयामि। गुवाचम हाथ बढ़े दियो। नमस्ते मन्य रुद्र ईश्वरे बाहुभ्यां जात रुद्र मह देवानां तुमेवं शरणं। ओम गणानां त्वं गणपते गमहवामहे, प्रियाणां त्वं प्रियपते गमहवामहे, निधीनां त्वं निधिपते गमहवामहे। वसो मम गङ्गणपतये नमः, गङ्गणपतये महाभयामि, गङ्गणपतये त्रागच वरुणाय नमः, वरुणाय महाभयामि, वरुणाय त्रागच आदित्यादि नवग्रहे नमः, महाभयमत्रागच इन्द्रादि दशदिगपाय नमः, महाभयमत्रागच ग्रामदेवताय नमः, महाभयमत्रागच यतिष्ठाधिष्ठानकृतः आसनं नमः। ओम पादासनं नमः, ओम पाद्यं नमः, ओम गन्धं स्वाहा, ओम धूपार्थे आचमनं सदाः, ओम दीपार्थे आचमनं सदाः। जलधारं कुरुः पुष्पाणि विनियोजिताभूषणं ते पुष्पाणि दद्यतोः। ओम शिवन महागणाधिपते नमः, ओम पाणिहृणाभ्य नमः, ओम सचिप्रन्दराभ्य नमः, ओम मातृपितृकमलेभ्य नमः, ओम कुलदेवताभ्यो नमः, ओम वास्तुदेवताभ्यो नमः, ओम लक्ष्मीनारायणाभ्यो नमः, ओम महेश्वराभ्यो नमः, ओम सर्वेभ्यो देवेभ्यो नमः, ओम सर्वेभ्यो ब्राह्मणेभ्यो नमः, ओम कुलदेवता लक्ष्मीगणसाभ्यो नमः नमः। ओम लाभदजाजयं स्थिता द्रुतं स्थिता पराजयः यशामिन्देवरवश्याम हृदयस्थो जनार्दनः अभिवृतार्थसिद्ध्यार्थः उचितो सुरासर सर्वविघ्न विनाशाय गणाधिपतये नमः। ओम गणपत्यादि गणपूजितः पंचदेवताभ्यो तथा विभागं अक्षतय सहित पुष्पाणि विनियोजयेत्। ओम वृक्षणं वृक्षणं चैवः कारणं तावधव कुण्ठनं कुण्ठनं गणाय नमः, महालक्ष्मी नमः। आवाहन संस्थावन शनिध्यान सकलीकरण अवगुंठन गुंठन घनमुद्रा रसमुद्रा अमृतकणानि महामुद्रा। ओम गणपत्यादि पंचदेवताभ्यो यथा विभागं चण्ड नैवेद्यान्ते हातवद्यान्ते हातवद्यान्ते चण्ड नैवेद्यान्ते आचमनं समर्पयामि। ओम प्रणय अपनय वनय उदनय समनय स्वाहा। ब्रह्मणे आचमनं सुदाः कवचाय हुं शिरसि स्वाहा। चक्रेभ्यां नमः, हृदयाय नमः, शिखाय भूषण कलत्रपुष्टाभ्यमत्रापट भूर्भुवस्व तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि अधिययन प्रचोदयात्। सहना भवतु सहना विनतु सह विद्याकरवामहे तेजस्विनाज्ञपदयो शान्तिः भवतु। अवनिराद्रौ शङ्खमध्ये शतदलकमले रतनसिंहासनास्तं सर्वालङ्कारजुगुतं नवघनरुचिरं संयुक्तं चाग्रजेन भद्राया वामभागे रथचरणयुतं ब्रह्मारुद्रेन्द्रवन्द्यं वेदानं सारमेकं सजलपरिवृतं ब्रह्मदारु स्मरामि। नीलाचलनिवासाय नित्याय परमात्मने बलभद्रसुभद्राभ्यं जगन्नाथाय ते नमः। सुदर्शनसहिताय महालक्ष्मी सरस्वती तेत्तीसकोटि देवताभ्यो तुभ्यतो अलङ्कृतामि। ओम लक्ष्मी गणसाभ्यं नमः। ओम लक्ष्मी गणसाभ्यं महावयामि। ओम लक्ष्मी गणसाभ्यं अत्रागच्छ। ओम लक्ष्मी गणसाभ्यं हेतिष्ठ। ओम लक्ष्मी गणसाभ्यं अधिष्ठानकृतः मण्डलमध्यस्थः अधिष्ठानकृतमत्कृता पूजागृहाणं अक्षतय सहित पुष्पाणि विनियोजयति। नानापुष्पस्य पुष्पाणि माल्यका विनिभो प्रभुः मयादितानि पुष्पाणि गृहाणं परमेश्वरः चन्दनं महापुण्यं पवित्रं पापनाशनम् आपदे हरितनित्यं लक्ष्मी वस सदाः कुङ्कुमात परिहरतुः नामतं पुरुषवयः ज्येष्ठेभ्यः अक्षताय अलङ्कृतामि। हरवस्त गणपत्वा वनस्पतिरसदिव्या गन्धादे सुमनहरं आघ्रेयं सर्वदेवाय धूपं समर्पयामि। भूदीपदेवरूपस्य कर्मसखे वित्वाः जपत्कर्म समापितो तावसूत्रवः दीपं समर्पयामि, धूपं समर्पयामि। दीपार्थयाचमनं सुदाः धूपार्थयाचमनं सुदाः नवधारं कुरुः पुष्पाणि विनिजज्योति आभूषणं ते भक्तिपुत्र नमस्कुरामि। हरि ओम्।